गम्यं जन्मदाश्रयः असंशयं समग्रं मां तथा ज्ञास्यसि तच्छृणु ज्ञानं तेहं परिज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयो यत् ज्ञातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः मनो बुद्धिरेव च अहङ्कार इति यं मे बुद्ध्या प्रकृतिरष्टदा अपरेयवितत्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु सप्तके पौरुषं नृषु पुण्यो गन्धो पृथिव्यां च तेजश्चास्मिन् भावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां बुद्धि पार्थ सनातनं बुद्धिमतामस्मि तेजस्तेजस्विनामहम्. Very good. Thank you, Manoj. Very nice, very nice.